श्री लक्ष्मी नारायण कवचम्। श्री भैरवुवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्रवलवान् लोके वरुणो यादसां पतिः। कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादेश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितो यं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमेश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः। श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितां चतुर्बाहुं लक्ष्मी नारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः। हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। काङ्घं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं ढं ढं कटिं पातु नारायणाय नायकः। तं थं धं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसो लक्ष्मी गदाधरः। सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं णं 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 मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य माम्। वरुणः पश्चिमे व्यान्मां वायव्येवतु मामरुत्
उत्तरे धनदः पायात् ईशान्यामे शरुवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वद्धोदित्यमूर्ध्वे ब्रह्मावतास्य माम् दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रेव्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विक्ष्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायास्य मां केशवः ह्रीं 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 ह्रः हसौ हस हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यान्त्रिदिवौकसां दशवारं पठे रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभे पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन नः सिद्धिः शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं
वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीलक्ष्मी नारायण कवचम् श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः
सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्रवलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादेश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजां पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितां चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकाण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कां खां गां घां गुदां पातु श्रीं लक्ष्मी कैटभान्तकः चां छां जां झां पातु शिष्णं लक्ष्मी लक्ष्मीश्वरः प्रभुः टां ठां डां ढां कटिं पातु नारायणाय नायकः तां थां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसो लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङङ् मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमेव्यान्मां वायव्येवतु मामरुत् उत्तरे धनुः पायात् ईशान्यामे शरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीसा परमार्थदा अनन्तः पात्वद्धोदित्यमूर्ध्वे ब्रह्मावतास्य मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रेव्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं
विक्ष्वक्षीणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर्यरिपुतः पायास्य मां केशवः ह्रीं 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 ह्रः हसौ हस हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यान्त्रिदिवौकसां दशवारं पठे रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचिन्पदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभे पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्यास्य पार्वती विना निर्नः सिद्धिः शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं
पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनां योगरूपिणाम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते। श्रीलक्ष्मी नारायण कवचम् श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमाबीजां पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्गसिद्ध्यर्थं
विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिवऋषिः त्रिष्टुप् छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकां भोगापवर्ग सिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितां चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः। हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकाण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। काङ्घां गां घां गुदां पातु श्रीं लक्ष्मी कैटभान्तकः। चां छां जां झां पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टां ठां डां ढां कटिं पातु नारायणाय नायकः। तां थां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसो लक्ष्मी गदाधरः। सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङङ् मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां। वरुणः पश्चिमेव्यान्मां वायव्येवतु मामरुत्। उत्तरे धनदः पायात् ईशान्यामे शरोवतु। वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किता। शशूला सर्वदा पान्तु दिगीसा परमार्थदा। अनन्तः पात्वद्धोदित्यमूर्ध्वे ब्रह्मावतास्य मां। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादो नरसिंहकः। संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विक्ष्वक्षीणस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसौ ह्रीं श्रीं मूलं लक्ष्मी नारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायास्य मां केशवः। ह्रीं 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 ह्रः हसौ हस हसौ वह्निर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं
लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवदनं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यान्त्रिदिवौकसां दशवारं पठे रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचिन्पदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभे पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्यास्य पार्वती विना निरनः सिद्धिः शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां
वन्दे भूतमयं प्रभुम् इति नाम सतां दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायण सहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम्। अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपं नित्यं सर्वपापैः प्रमुच्यते। श्रीलक्ष्मीनारायण कवचम्। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितां चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकां सशिरोरुहं
ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रे वता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकाण्ठां सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः काङ्घां गां घां बुधां पातु श्रीं लक्ष्मी कैटभान्तकः चां छां जां झां पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टां ठां डां ढां कटिं पातु नारायणाय नायकः तां थां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वां पातु जङ्घे हसौ लक्ष्मी गदाधरः सां सां सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङङ् मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमेव्यान्मां वायव्येवतु मामरुत् उत्तरे धनदः पायात् ईशान्यामे शरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीसा परमार्थदा अनन्तः पात्वद्धोदित्यमूर्ध्वे ब्रह्मावतास्य मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विक्ष्वक्षेणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायास्य मां केशवः ह्रीं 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 ह्रः हसौ हस हसौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यान्त्रिदिवौकसां दशवारं पठे रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचिनपदस्थोऽपि
यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभे पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्यास्य पार्वती विनानेन नः सिद्धिः शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चान्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुस्तोत्रम्। हर
अर्जुनुवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष केशव। श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपं नित्यं सर्वपापैः प्रमुच्यते। श्रीलक्ष्मी नारायण कवचम्। श्रीभैरवोवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरो विधनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितो यं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमेश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मी नारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितां चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णु समन्ततः हसो नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकाण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः
ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कां खां गां घां बुधां पातु श्रीं लक्ष्मी कैटभान्तकः चां छां जां झां पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टां ठां डां ढां कटिं पातु नारायणाय नायकः तां थां दां धां पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङङ् मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमेव्यान्मां वायव्येवतु मामरुत् उत्तरे धनुः पायात् ईशान्यामे शरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीसा परमार्थदा अनन्तः पात्वद्धोदित्यमूर्ध्वे ब्रह्मावतास्य मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादो नरसिंहकः संकर्षणो अर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विक्ष्वक्षीणस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाश्च मां केशवः ह्रीं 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 ह्रः हसौ हस हसौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाविधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यान्त्रिदिवौकसां दशवारं पठे रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदां पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यां यः पठे नित्यं कवचन्मन्मखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं ससाधकः गन्धाष्टकेन विलिख्येद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्धनि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृदवत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभे पुत्राश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्
वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्यास्य पार्वती विनानेन नः सिद्धिः शान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययं नारायणं गदाधक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशां योगनिष्णातं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णोः सायुज्यमवाप्नुयात् चान्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः श्रीविष्णुस्तोत्रम् अर्जुन उवाच किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशव श्रीभगवानुवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं
दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरे नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापैः प्रमुच्यते।